हनुमान जी का यह दिव्य मंत्र एक ऐसा चमत्कार है जो आपके जीवन की दिशा बदलकर आपको धनवान बनाने का सामर्थ्य रखता है भक्तों। क्योंकि हमारे शास्त्रों में एक अत्यंत दिव्य और गुप्त प्रसंग आता है। जब भगवान श्री राम ने लंका पर विजय प्राप्त कर ली थी, तब उन्होंने कुबेर देव को आदेश दिया था कि हनुमान जी के भक्तों के लिए धन और ऐश्वर्य के द्वार हमेशा खुले रखे जाएं। इसलिए हनुमान जी केवल बल के ही नहीं, बल्कि संपूर्ण ऐश्वर्य के भी प्रदाता हैं। मान्यता है कि जो भक्त पवन पुत्र के इस तीव्र फल देने वाले स्वरूप की शरण में आता है, उसके जीवन से आकस्मिक धन हानि और दुर्भाग्य के बादल क्षण भर में छंट जाते हैं। प्राचीन काल से ही ऋषियों ने अचानक आने वाले आर्थिक संकटों को मिटाकर घर में लक्ष्मी की अक्षय वर्षा के लिए ऐसे कई दिव्य मंत्र का आश्रय लिया है। आज हम उन्हीं मंत्रों से लिया गया हनुमान जी का एक चमत्कारी मंत्र का पाठ करेंगे, जो आपके भाग्य के नष्ट हो रहे सौभाग्य को फिर से जीवित करने का सामर्थ्य रखता है। भक्तों, यह मंत्र सीधे तौर पर आपके घर की सीमा में चारों ओर से धन और संपत्ति को आकर्षित करने का कार्य करता है। क्योंकि यह महामंत्र साक्षात राम भक्त और दैत्य दलन करने वाले बजरंग बली को समर्पित है। भक्तों, जब आप इस मंत्र पाठ को पूर्ण निष्ठा के साथ सुनते हैं, तो यह आपके अस्तित्व में छिपे नकारात्मक प्रभावों को मिटाकर यश और उत्तम आरोग्य की शक्ति जागृत करता है। और यह मंत्र प्रार्थना करता है कि प्रभु की कृपा से आपके घर में इच्छित संपत्ति का आगमन हो और लक्ष्मी जी की अक्षय वर्षा आपके वित्त कोष को चारों ओर से परिपूर्ण कर दे। इस दिव्य ध्वनि के प्रभाव से आकस्मिक रूप से होने वाले धन के नुकसान रुक जाते हैं और सौभाग्य का उदय होता है। यह पावन शक्ति आपके जीवन में चिरकाल तक सुख, समृद्धि और कीर्ति को स्थापित करती है। जैसे पारस पत्थर लोहे को सोना बना देता है, वैसे ही यह हनुमान मंत्र आपके जीवन की दरिद्रता को मिटाकर उसे ऐश्वर्य से सराबोर कर देता है। याद रखिए भक्तों, हनुमान जी की साधना में आपका अटूट विश्वास ही वह सबसे बड़ा चमत्कार है जो आपकी आर्थिक स्थिति को पूरी तरह बदल सकता है। जब आप बिना किसी संदेह के इस मंत्र पाठ को ध्यान से सुनते हैं, तो यह आपके धनवान बनने और जीवन की खुशहाली की एक अटूट नींव रख देता है। तो आइए इस मंगलकारी और चमत्कारी साधना को अपने जीवन का हिस्सा बनाएं। इस मंत्र पाठ को पूर्ण श्रद्धा के साथ संख्या के अनुसार पूरा 108 बार श्रवण करें और अनुभव करें कि कैसे हनुमान जी की कृपा से आपके जीवन में खुशहाली और अपार धन का आगमन होता है। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम सम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिं प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमां सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिं प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमां सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिं प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमां सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिं प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमां सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिं प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमां सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिं प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमां सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिं प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमां सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णां करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवनसुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवनसुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवनसुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवनसुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवनसुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवनसुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम् आरोग्यं यशः च मम अस्तित्वे चिरं सन्धत्सु सन्धत्सु स्वाहा। ॐ हं श्रीं क्लीं पवनसुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु। अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम। श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चिरम संधत्सु संधत्सु स्वाहा। ॐ हम श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। ॐ हं श्रीं क्लीं पवन सुताय संपूर्ण ऐश्वर्य प्रदाय राम भक्ताय दैत्य दलन कत्रे तीव्र फलम धन सिद्धिम प्रदायक मम आकस्मिक अर्थ क्षयम सौभाग्यम नाशम च क्षणशः विलयम विलयम यातु अभीष्ट संपदम मम गृह सीमाम सतसः उपगच्छतु उपगच्छतु। लक्ष्मी अक्षय वर्षा मम वित्त कोशम समन्ततः पूर्णाम पूर्णाम करोतु। उत्तमम आरोग्यम यशः च मम अस्तित्वे चीरम संधत्सु संधत्सु स्वाहा। यदि आप भी चाहते हैं कि आपके पास धन दौलत और पैसा रोज आता रहे तो अपने कर्मों को पवित्र रखें और 11 से 108 दिनों तक नित्य दिन जब भी आपको समय मिले इस मंत्र पाठ को बजाइए और इसे एक बार पूरा जरूर सुनिए। वीडियो को लाइक और शेयर अवश्य कीजिए। यदि आप इस दरबार में पहली बार पधारे हैं तो चैनल को सब्सक्राइब करें और दरबार की घंटी जरूर बजाएं ताकि पवन पुत्र हनुमान जी का आशीर्वाद आप पर सदैव बना रहे। जय श्री राम, जय हनुमान।